નમસ્કાર, આપ જોઈ રહ્યા છો લખત ન્યૂઝ અપડેટ ચેનલ। તમામ સમાચાર અને અપડેટ મેળવવા માટે ચેનલને સબસ્ક્રાઇબ કરો અને બેલ આઇકન પર ક્લિક કરો જેથી તમામ સમાચાર અને અપડેટ તમને મળી રહે। શેટલા ગામે શ્રી દુધેશ્વર મહાદેવ મંદિર પૂર્વ પ્રતિષ્ઠા મહોત્સવનું આયોજન કરવામાં આવ્યું। આચાર્ય પ્રદીપ ભવાની શંકર ઉપાધ્યાય ઉપસ્થિત રહ્યા। हृदयेन त्वं तन्त्वं वर्तयस्य तस्याः सन्तु यजमानस्य कामाः महाभागा सर्वतीर्थान्तिरन्त्यतामित अस्त्वा प्रार्थयन्ति देवी भवत्वं कुलवर्धिनी वर्धिनित्यं महाभूता महातीर्थोदकान्तिके वर्धिनित्यं जगन्माता भवत्वं कुलवर्धिनी त्वययोगनकलाभुजगम्पुनमिदं जगन्मादाय अन्याः पूज्याः वर्धिनी कलशाधिष्ठदेवता ब्रह्मः प्रियतां नमः। पुनः यजमान हस्ते करसूपरि वाजामि ब्रह्मणा वन्दमान सदा शास्ति यजमानो हविर्भिः यजमानो वरुणे समानायुः प्रमुखैः वर्षे भङ्गाय सपरिवरुणं सम्पूजयामि वां त्रिवारं ॐ दीर्घानागानद्यो हविरेष्णु सतसृष्टिकाण्डवरचयिता नमो नमः। हे आद्यगुरु शङ्कर पिता, हे आद्यगुरु शङ्कर पिता, हे आद्यगुरु शङ्कर पिता, हे आद्यगुरु शङ्कर पिता नटराज राज नमो नमः। सतसृष्टिकाण्डवरचयिता नटराज राज नमो नमः। शिवज्ञानगङ्गा चन्द्रमा चित्तब्रह्मज्योतिललाटमा शिवज्ञानगङ्गा चन्द्रमा चित्तब्रह्मज्योतिललाटमा शिवज्ञानगङ्गा चन्द्रमा चित्तब्रह्मज्योतिललाटमा शिवज्ञानगङ्गा चन्द्रमा चित्तब्रह्मज्योतिललाटमा